अथ 30 सर्गः। हनुमानपि विक्रान्तः सर्वम् शुश्राव तत्त्वतः। सीतायास्त्रिजटायाश्च राक्षसीनाम् च तर्जितम् अवेक्षमाणस्ताम् देवीम् देवतामिव नन्दने। ततो बहुविधाम् चिन्ताम् चिन्तयामास वानरः। याम् कपीनाम् सहस्राणि सुबहून्ययुतानि च दिक्षु सर्वासु मार्गम् ते सेयमासादिता मया। चारेण तु सुयुक्तेन शत्रोः शक्तिमवेक्षता गूढेन चरता तावदवेक्षितमिदम् मया। राक्षसानाम् विशेषश्च पुरी चेयम् निरीक्षिता राक्षसाधिपतेरस्य प्रभावो रावणस्य च यथा तस्या प्रमेयस्य सर्वसत्त्वदयावतः। समाश्वासयितुम् भार्याम् पतिदर्शनकाङ्क्षिणीम् अहमाश्वासयाम्येनाम् पूर्णचन्द्रनिभाननाम् अदृष्टदुःखाम् दुःखस्य न ह्यन्तमधिगच्छतीम् यदि ह्यहम् सतीमेनाम् शोकोपहतचेतनाम् अनाश्वास्य गमिष्यामि दोषवद्गमनम् भवेत्। गते हि मयि तत्रेयम् राजपुत्री यशस्विनी परित्राणमपश्यन्ती जानकी जीवितम् त्यजेत्। यथा च स महाबाहुः पूर्णचन्द्रनिभाननः समाश्वासयितुम् न्याय्यः सीतादर्शनलालसः। निशाचरीणाम् प्रत्यक्षमक्षमम् चाभिभाषितम् कथम् नु खलु कर्तव्यमिदम् कृच्छ्रगतो ह्यहम्। अनेन रात्रिशेषेण यदि नाश्वास्यते मया सर्वथा नास्ति सन्देहः परित्यक्ष्यति जीवितम्। रामस्तु यदि पृच्छेन्माम् किम् माम् सीता ब्रवीद्वचः किमहम् तम् प्रतिब्रूयामसम्भाष्य सुमध्यमाम्। सीता सन्देशरहितम् मामितस्त्वरया गतम् निर्दहेदपि काकुत्स्थः क्रोधतीव्रेण चक्षुषा। यदि वोद्योजयिष्यामि भर्तारम् रामकारणात् व्यर्थमागमनम् तस्य ससैन्यस्य भविष्यति। अन्तरम् त्वहमासाद्य राक्षसीनामवस्थितः शनैराश्वासयाम्यद्य सन्तापबहुलामिमाम्। अहम् ह्यतितनुश्चैव वानरश्च विशेषतः वाचम् चोदाहरिष्यामि मानुषीमिह संस्कृता। यदि वाचम् प्रदास्यामि द्विजातिरिव संस्कृता रावणम् मन्यमाना माम् सीता भीता भविष्यति। अवश्यमेव वक्तव्यम् मानुषम् वाक्यमर्थवत् मया सान्त्वयितुम् शक्या नान्यथेयमनिन्दिता। सेयमालोक्य मे रूपम् जानकी भाषितम् तथा रक्षोभिस्त्रासिता पूर्वम् भूयस्त्रासमुपैष्यति। ततो जातपरित्रासा शब्दम् कुर्यान्मनस्विनी जानानामाम् विशालाक्षी रावणम् कामरूपिणम्। सीतया च कृते शब्दे सहसा राक्षसीगणः नानाप्रहरणो घोरः समेयादन्तकोपमः। ततो माम् सम्परिक्षिप्य सर्वतो विकृताननाः वधे च ग्रहणे चैव कुर्युर्यत्नम् महाबलाः। तम् माम् शाखाः प्रशाखाश्च स्कन्धांश्चोत्तमशाखिनाम् दृष्ट्वा च परिधावन्तम् भवेयुः परिशङ्किताः। मम रूपम् च सम्प्रेक्ष्य वने विचरतो महत् राक्षस्यो भयवित्रस्ता भवेयुर्विकृतस्वराः। ततः कुर्युः समाह्वानम् राक्षस्यो रक्षसामपि राक्षसेन्द्रनियुक्तानाम् राक्षसेन्द्रनिवेशने। ते शूलशरणिस्त्रिंश विविधायुधपाणयः आपतेयुर्विमर्देऽस्मिन् वेगेनोद्वेगकारणात् संवृद्धस्तैस्तु परितो विधमे राक्षसम् बलम्। शक्नुयाम् न तु सम्प्राप्तुम् परम् पारम् महोदधेः माम् वा गृह्णीयुरावृत्य बहवः शीघ्रकारिणः।
स्यादियम् च गृहीतार्था मम च ग्रहणम् भवेत् हिंसाभिरुचयो हिंस्युरिमाम् वाजनकात्मजाम् विपन्नम् स्यात् ततः कार्यम् रामसुग्रीवयोरिदम् उद्देशे नष्टमार्गेऽस्मिन् राक्षसैः परिवारिते सागरेण परिक्षिप्ते गुप्ते वसति जानकी विशस्ते वा गृहीते वा रक्षोभिर्मयि संयुगे नान्यम् पश्यामि रामस्य सहायम् कार्यसाधने विमृशंश्च न पश्यामि यो हते मयि वानरः शतयोजनविस्तीर्णम् लङ्घयेत महोदधिम् कामम् हन्तुम् समर्थोऽस्मि सहस्राण्यपि रक्षसा न तु शक्ष्याम्यहम् प्राप्तुम् परम् पारम् महोदधेः असत्यानि च युद्धानि संशयो मे न रोचते कश्च निःसंशयम् कार्यम् कुर्यात् प्राज्ञः स संशयम् एष दोषो महान् हि स्यान्मम सीताभिभाषणे प्राणत्यागश्च वैदेह्या भवेदनभिभाषणे भूताश्चार्था विरुध्यन्ति देशकालविरोधिताः विक्लवम् दूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्ति हि कार्याणि दूताः पण्डितमानिनः न विनश्येत् कथम् कार्यम् वैक्लव्यम् न कथम् मम लङ्घनम् च समुद्रस्य कथम् नु न वृथा भवेत् कथम् नु खलु वाक्यम् मे शृणुयान्नोद्विजेत च इति सञ्चिन्त्य हनुमांश्चकारमतिमान्मतिम् राममक्लिष्टकर्माणम् सुबन्धुमनुकीर्तयन् नैनामुद्वेजयिष्यामि तद्बन्धुगतचेतना इक्ष्वाकूणाम् वरिष्ठस्य रामस्य विदितात्मनः शुभानि धर्मयुक्तानि वचनानि समर्पयन् श्रावयिष्यामि सर्वाणि मधुराम् प्रब्रुवन् गिरम् श्रद्धास्यति यथा सीता तथा सर्वम् समादधे इति स बहुविधम् महाप्रभावो जगतिपतेः प्रमदामवेक्षमाणः मधुरमपि तथम् जगादवाक्यम् द्रुमविटपान्तरमास्थितो हनूमान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 30 सर्गः।